ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। गतपाठे अस्माभिः किं किं पठितं तदेकवारं स्मरामः। गतपाठे द्वन्द्वसमासस्य प्रथमस्य पाठस्य अस्माकम् आरम्भः आसीत्। तत्र चार्थे द्वन्द्वः इति सूत्रमादाय विचारः प्रचलति। चकारः यः भवति तस्य यः अर्थः भवति तस्मिन् अर्थे द्वन्द्वसमासः भवति। तत्र चत्वारः चार्थाः प्रसिद्धाः: समुच्चयः, अन्वाचयः, इतरेतरयोगः, समाहारः च। तेषु अस्माभिः पठितं परस्पर निरपेक्षस्य अनेकस्य एकस्मिन् क्रियापदे अन्वयः समुच्चयः भवति इति। ततः अन्यतरस्य आनुषङ्गिकत्वेन अन्वाचयः इति चार्थः भवति। आनुषङ्गिकत्वे एकत्रैव अन्वयः इत्यर्थः। मिलितानाम् एकस्मिन्नेव पदे अन्वयः इतरेतरयोगः भवति। समूहः समाहारः भवति इति। एतावन्तः केचन विषयाः अस्माभिः उदाहरणपूर्वकं विचारिताः। इदानीं तत्रैव अग्रे विचारः अस्माकं जायमानः वर्तते, तत्रैव अग्रे विचारः कर्तव्यः अस्ति। एवं चतुरः अपि चार्थान् परिचाय्य ततः परम् अग्रे उदाहरणानि दास्यति ग्रन्थकारः। यद्यपि तानि उदाहरणानि प्रतिचार्थम् उदाहरणानि यानि सन्ति तानि व्याख्यात्रा प्रदत्तानि एव। व्याख्यात्रा तानि एव उदाहरणानि यत्र प्रदत्तानि सन्ति, यानि उदाहरणानि मूले इदानीम् उच्यमानानि सन्ति। परन्तु तत्र एव विषयस्य स्पष्टता भवतु इति कृत्वा तच्चार्थव्याख्यानावसरे व्याख्यात्रा तच्चार्थसम्बद्धम् उदाहरणम् अपि तत्र उपस्थापितं भवतु। अग्रे गच्छामः। किं कथयति? तत्रेति एतावत्पर्यन्तम् अस्माभिः व्याख्यानं पठितमासीत् खलु। संज्ञापरिभाषमधीते इत्यादौ समूहस्य क्रियान्वयस्तु समूहिद्वारा बोध्यम् इत्यरम्। तस्याः पङ्क्तेः अर्थः आसीत् नाम संज्ञापरिभाषम् अधीते इत्यादि प्रयोगेषु समूहस्य क्रियान्वयः नाम समूहः यः वर्तते तस्य क्रियायाम् अन्वयः नाम सम्बन्धः यः वर्तते सः समूहिद्वारा बोध्यम्। समूहः अस्य अस्ति इति समूहि। तर्हि संज्ञापरिभाषम् इत्यत्र समूहिनः के चेत् संज्ञाशब्दाः अपि च परिभाषा संज्ञाः अथवा संज्ञाः तत्र समूहिन्यः सन्ति, परिभाषाः तत्र समूहिन्यः सन्ति। अतः तद्वारा क्रियान्वयः भवति इति। अतः सः विषयः समाहारविषये उक्तः आसीत्। अग्रे कथयति अधुना तत्रेति। मूले उक्तं किमुक्तं? तत्र ईश्वरं गुरुं च भजस्व इति समुच्चये भिक्षामटगान् चानय इत्यन्वाचये च। तत्र ईश्वरं गुरुं च भजस्व इति समुच्चये। तत्र ईश्वरं इति प्रथमं यद् उदाहरणमस्ति तद्विषये कथयति व्याख्याता। समुच्चयोदाहरणमिदम्। इदमुदाहरणं समुच्चयस्य वर्तते इत्यर्थः। भिक्षाम् अटगान् चानय
इत्युदाहरणं च अनुपदमेव व्याख्यातम्। उदाहरणद्वयमेव मया अनुपदमेव व्याख्यातं, नाम व्याख्यानावसरे मया इदं द्वयमपि उदाहरणं व्याख्यातम् इति कथयति। तत्र कथयति असामर्थ्यात्। मूले किमुक्तं तत् पश्यन्तु। ईश्वरं गुरुं च भजस्व इति समुच्चये भिक्षामटगाञ्चानय इत्यन्वाचये च न समासः, नाम प्रथमचार्थयोः समासः न भवति। प्रथमः यः चार्थः यत्र भवति, यस्मिन् वाक्ये अन्तर्भवति, तस्मिन् चार्थे समासः न भवति। द्वितीयः यः सः कः, समुच्चयः इति। द्वितीयः यः चार्थः वर्तते अन्वाचयः इत्याख्यः, तत् अन्वाचयार्थे चार्थे गम्यमाने अपि समासः न भवति। कुतः न भवति कथयति। किम् असामर्थ्यात्। अत्र सामर्थ्यं नास्ति। कीदृशं सामर्थ्यं नास्ति? एकार्थी भावसामर्थ्यं नास्ति। एकार्थी सामर्थ्यम् अस्माभिः द्विविधं पठितमासीत् खलु। क्व समर्थः पदविधिः इत्यत्र। अतः तत्र एकार्थी भावसामर्थ्याभावात्, एकार्थी भावाभावात् समासः न भवति। समासाय सामर्थ्यम् अपेक्षितम्। नाम कश्चन कस्यचित् एकस्य अर्थस्य अनयोः समुच्चययोः अनयोः चार्थयोः प्रतीतिः न जायते। अतः असामर्थ्यम् अत्र भवति। कथयति अग्रे। कथम् असामर्थ्यम् इति प्रतिपादयति कः व्याख्याता। ईश्वरं गुरुं च भजस्व इत्यत्र उक्तरीत्या, नाम यथा मया पूर्वं व्याख्यातं, मया नाम व्याख्यात्रा, ईश्वर-गुरुशब्दयोः परस्परनिरपेक्षयोः आवृत्ते भजस्व इति पदे क्रमेण अन्वयात् परस्परम् अन्वयाभावात् असामर्थ्यम् अस्ति इति। एवं खलु। तस्मिन् उदाहरणे द्वयो, नाम ईश्वरस्य अपि च गुरुः इत्यनयोः उभयोः परस्परं निरपेक्षत्वं वर्तते। निरपेक्षत्वं कथं वर्तते इति अस्माभिः पूर्वं चर्चितं खलु। परस्परनिरपेक्षयोः तत्र भजस्व इति यत् क्रियापदं वर्तते तत्र क्रमेण अन्वयः भवति। अतः क्रमेण अन्वयात् परस्परम् अन्वयात् भावः सम्पद्यते। तयोः पदयोः मिथः अन्वयाभावः सम्पद्यते, नाम सम्बन्धाभावः सम्पद्यते। तत्सम्बन्धाभावात् अथवा तद् अन्वयाभावात् प्रकृते उभाभ्यां पदाभ्यां कस्यचित् एकस्य अर्थस्य प्रतीतिः न जायते। अतः एकार्थी भावाभावः अत्र जायते। एकार्थी भाव सामर्थ्यस्य अभावः अत्र जायते उभयोः मिथः अन्वयाभावात्। अतः अत्र असामर्थ्यं वर्तते। अत एव ईश्वरः गुरुः अनयोः च तत्र समासः न भवति। अतः समुच्चये चार्थे गम्यमाने कदापि समासः भवितुं नार्हति असामर्थ्यात् इति बुद्धौ स्थापनीयम्। ततः अग्रे कथयति भिक्षामटकाञ्चानय इत्यत्र तु भिक्षागवोः अटने आनयने च क्रमेण परस्परवार्ता अनभिज्ञयोः एव अन्वयात् परस्परान्वयाभावात् असामर्थ्यं स्पष्टमेव। कोऽर्थः नाम पश्यन्तु। भिक्षाम् गाञ्चानय,
मुख्यं कार्यं भिक्षार्थम् अटनम्। आगमनसमये आनुषङ्गिकत्वेन गौः यदि लब्धः तर्हि तस्यापि आनयनं भवतु। तर्हि इत्यस्मिन् प्रयोगे तु कथयति भिक्षागवोः आनयने अटने आनयने च क्रमेण परस्परवार्ता अनभिज्ञयोः एव अन्वयात्। नाम वार्ता अनभिज्ञयोः कयोः? भिक्षागवोः इति। परस्पर वार्ता अनभिज्ञयोः नाम प्रसङ्गानभिज्ञयोः इति। भिक्षाटनम् अस्ति, तत्र मध्ये प्रसङ्गवशात् यदि गौः लब्धः तर्हि सः अपि आनेयः। वस्तुतः सः आनेयः इति नास्ति। इति कारणात् भिक्षा या वर्तते गौः च या वर्तते तयोः परस्परम् अन्वयाभावः जायते। अन्वयाभावादेव प्रकृते असामर्थ्यं भवति। असामर्थ्यं च यत्र भवति तत्र समासः भवितुं नार्हति। अतः द्वितीयः यः चार्थः वर्तते अन्वाचयः, तत्रापि सुतरां कदापि सामर्थ्यं न भवति। अतः सामर्थ्याभावात् तत्रापि समासः भवितुं नार्हति। एवं खलु? तृतीयं परिशीलयति। कथयति तृतीय इतरेतरयोगमुदाहरति धवखदिरौ इति। मूले उक्तं धवखदिरौ। कथयति व्याख्याता धवश्च खदिरश्चेति द्वन्द्वः। कथयति धवः वृक्षविशेषः, खदिरः प्रसिद्धः। खदिरः अपि वृक्षविशेषः भवति, सोऽपि प्रसिद्धः इति। तत्र अस्माकं प्रान्ते उच्यते खदिरस्य नाम खैर् इति। आयुर्वेदे प्रसिद्धः वृक्षः, अनेकविधम् औषधं तेन निर्मीयते। बहूनां च रोगाणाम् उपचाराय खदिरस्य प्रयोगः क्रियते। भवतु। एवञ्च धवोऽपि वृक्षः, खदिरोऽपि प्रसिद्धः कश्चन वृक्षः। तौ समुदितौ इति बोधः। धवश्च खदिरश्च इति विगृह्यमाणे चकारद्वयश्रवणेन तत्र समुदितयोः उभयोः अपि युगपत् बोधः जायते। समीचीनम्। अतः तत्र समासः भवति। कुतः? सामर्थ्यम् अस्ति। युगपत् कस्यचित् अर्थस्य उपस्थितिः जायते। नाम युगपत् द्वयोः अपि समुदितयोः अर्थबोधः तत्र चकारद्वय निवेशेन जायते। तेन प्रकृते सामर्थ्यमपि अस्ति। अतः सामर्थ्यात् प्रकृते समासः अपि भवत्येव इति। इतः प्राक्तनपङ्क्तौ किं कथयति तत् पश्यन्तु। ततश्च इतरेतर योग समाहारयोः एव चार्थयोः परस्पर साहित्यसत्वात् समर्थत्वेन द्वन्द्व समासः विस्तरस्तु मंजूषायां द्रष्टव्यः। तदेव अयं स एव अभिप्रायः। नाम आदौ उक्त्वा आदौ इदं प्रतिपादितवान्। नाम समुच्चये अन्वाचये च समासः न भवति, परन्तु इतरेतर योगे अपि च तत्र समाहारे एव विद्यमानौ यौ चार्थौ चार्थयोः एव समाहारः भवति। कुतः? परस्पर साहित्यसत्वात्। साहित्यम् इतरेतर योगे अपि भवति। साहित्य नाम साहचर्यम्। इतरेतर योगे अपि भवति, समाहारे अपि भवति। तत् कथं भवति तदस्माभिः गतदिवसे ज्ञातमेव। विस्तरस्तु मञ्जूषायां द्रष्टव्यः। नागेशभट्टेन रचितः मञ्जूषाख्यः ग्रन्थः
तस्मिन् इतोपि विस्तरेण भवन्तः द्रष्टुं शक्नुवन्ति। अत्र तु सामान्येन सूत्रावगमनाय अपेक्षितः विषयः उक्तः इति। ततः परम् इतरेतरयोगद्वन्द्वस्य अस्माभिः आरम्भः कृतः आसीत्। धवखदिरौ इति धवश्च खदिरश्चेति द्वन्द्वः, धवः वृक्षविशेषः, खदिरः प्रसिद्धः, तौ समुदितौ इति बोधः, समुदितौ स्तः इति कृत्वा तत्र मिथः अन्वयः अस्ति इति कृत्वा मिथः अन्वयवशात् तत्र सामर्थ्यम् अस्ति, सामर्थ्ये सति तत्र समासः भवितुम् अर्हति। सामर्थ्यं समासाय अपेक्षितं भवति इति अस्माभिः विविधरूपेण तत्र समर्थः पदविधिः इति समासप्रकरणारम्भे चर्चितमासीत्। अग्रे कथयति समाहारे तूदाहरति, समाहारे तु उदाहरति, किम् उदाहरति? संज्ञापरिभाषम् कथयति अग्रे। संज्ञा च परिभाषा च तयोः समाहारः इति विग्रहः। कथयति समाहारस्य एकत्वाद् एकवचनम्। समाहारे एकत्वं भवति इति कृत्वा समाहारः एकः एव भवति, नाम समूहः एव भवति इति कृत्वा एकत्वात् तत्र एकवचनम् एव भवति इति। अपि च सन्नपुंसकम् इत्यनेन सूत्रेण तस्य नपुंसकत्वं भवति। सन्नपुंसकम् इति च सूत्रम् अस्माभिः पूर्वं पठितम् अस्ति। अतः समाहारस्य सर्वदापि परिचयः नाम कः? तत्र सर्वदा एकवचनं भवति, नपुंसकलिङ्गं च भवति इति विषयः बहुधा चर्चितः अस्ति। विस्तरेण तु अत्र पठ्यमानं वर्तते, अग्रे च पठिष्यते। इति एतावान् विषयः चार्थान् आदाय व्याख्यातः ग्रन्थकारेण। सर्वस्यापि चार्थस्य एकमेकम् उदाहरणं प्रादायि, अपि च कस्मिन् कस्मिन् चार्थे सम्मासः सम्भवति, कस्मिंश्च न भवति इति युक्त्या प्रतिपादनं कृतम्। आहत्य लाघवेन वक्तव्यं चेत् यस्मिन् चार्थे गम्यमाने तत्र चकारयोगे विद्यमानेषु पदेषु यदि मिथः सामर्थ्यं वर्तते तर्हि समासः भविष्यति। मिथः यदि तेषु पदेषु सामर्थ्यं नास्ति तर्हि समासः न भविष्यति। समुच्चयार्थे चार्थे अन्वाचये च चार्थे सामर्थ्याभावः भवति इति कृत्वा समासः तयोः अर्थयोः गम्यमानयोः न भवति। इतरेतरयोगद्वन्द्वे समाहारद्वन्द्वे च इतरेतरयोगाख्ये चार्थे समाहाराख्ये च चार्थे सामर्थ्यं भवति इति कृत्वा तत्र समासः निर्बाधः समासः भवितुम् अर्हत्येव। समीचीनम्। इदानीम् एतावन्तं विचारं कृत्वा अग्रे कश्चन विचारः अत्र उच्यमानः वर्तते। कथयति ननु चार्थे द्वन्द्वः इत्यत्र सुप्सुपा इत्यनुवृत्त्या एव धवखदिरौ इत्यादि सिद्धेः अनेकग्रहणानुवृत्तिः व्यर्था। न वा? सूत्रार्थः कथं कृतः? अनेकं सुबन्तं चार्थे वर्तमानं वा समस्यते इति। अनेकमन्यपदार्थे इत्यस्मात् सूत्रात् कुतः अनेकम् इति पदं प्रकृते स्वीक्रियते? सुप्सुपा इत्यनेन एव खलु सिद्ध्यति। सुबामन्त्रदेवराङ्गवत्स्वरे इत्यतः सुप् इत्यनुवर्तते, सह सुपा इत्यस्मात् सुपा इत्यनुवर्तते। अतः धवखदिरौ इत्यादि धवखदिरौ अपि च संज्ञापरिभाषम् इत्यादि
प्रयोगाणां सिद्धिः भवत्येव खलु। अतः अनेकग्रहणस्य अनुवृत्तिः न कर्तव्या इति आशङ्क्य तत्र समाधानं कथयति। इत्यत आह किमाह अनेकोक्तेः इति मूले पश्यन्तु। अनेकोक्तेः होतृपोतृनेष्टोद्गातारः। अनेकमन्यपदार्थ इत्यस्मात् अनेक इति अनुवर्तनं स्वीकृतम्। अतः अनेकस्यापि पदस्य मिथः समासः द्वन्द्वे भवति। यदि तु अनेकस्य अनेकमिति पदस्य अनुवर्तनं न स्यात् तर्हि तु धवखदिरौ इति इत्यत्र द्वयोः एव पदयोः मिथः समासः स्यात्। अतः किम् उदाहृतं पश्यन्तु। होतृपोतृ इति होतृपोतृनेष्टोद्गातारः इति उदाहरणं साध्यमानं वर्तते। पश्यन्तु तत्र अनेकं पदं वर्तते, तस्य विग्रहं करोति अग्रे किम् होता च पोता च नेष्टा च उद्गाता च इति विग्रहे बहूनामपि द्वन्द्वार्थम् अनेकग्रहणम् इति भावः। नाम बहूनामपि द्वन्द्वसमासः यथा स्यात् तदर्थम् अनेकमन्यपदार्थे इत्यस्मात् अनेकम् इति इत्यस्य पदस्य ग्रहणं क्रियते इत्यर्थः। समीचीनम्। अग्रे कथयति आनङ्कृतो द्वन्द्वे ऋकारान्तस्य पदस्य आनङ् भवति द्वन्द्वे। द्वन्द्वे द्वन्द्वाख्ये द्वन्द्वे तत्रापि उत्तरपदे परतः इत्यपि न विस्मर्तव्यम् खलु। यतः आनङ्कृतो द्वन्द्वे इति सूत्रम् उत्तरपदाधिकारे वर्तते। उत्तरपदाधिकारो नाम अलुगुत्तरपदे इति षष्ठाध्यायस्य तृतीयः सः पादः। तत्र किमुच्यते ऋकारान्तानां विद्यायोनिसम्बन्धवाचिनां यः द्वन्द्वः तत्र उत्तरपदे परतः पूर्वपदस्य आनङादेशः भवति इति खलु। उदाह्रियते तत्र होता पोतारौ इति उदाह्रियते। समीचीनम्। तत्सूत्रम् आनङ्कृतो द्वन्द्वे इति सूत्रम् अस्माभिः अग्रे पठिष्यते। यद्यपि सद्यः एतावता तत्सूत्रं न पठितं वर्तते। तत्र अग्रिमप्रकरणेषु क्व पठिष्यते इति चेत् कथयामि। अस्मिन्नेव द्वन्द्वप्रकरणे अग्रे पठिष्यते। तत्र होता पोतारौ होतृपोतृनेष्टोद्गातारः इति इमानि उदाहरणानि साधयिष्यन्ते। अस्मिन्नेव उदाहरणे साधयिष्यन्ते। परन्तु तत्र सद्यः अत्र कश्चन विचारः आदौ अपेक्षितः वर्तते, अधुना क्रियमाणः वर्तते। समीचीनं भवतु। तर्हि किं कथयति, कः विचारः आरब्धः वर्तते नाम अनेकम् इति पदं द्वन्द्वे समस्यते, अतः अनेकम् इत्यस्य अनुवर्तनं स्वीकृतम्, अतः इमानि उदाहरणानि सिद्ध्यन्ति। तर्हि किं कथयति, आनङ्कृतो द्वन्द्वे इति नेष्टृशब्दस्य एव उत्तरपदपरकत्वात् आनङ्। समीचीनं। प्रयोगः कः साधनीयः? अस्माभिः प्रयोगः साधनीयः वर्तते होतृपोतृनेष्टोद्गातारः इति प्रयोगः साधनीयः अस्ति। तत्र होता च पोता च नेष्ठा च उद्गाता च इति लौकिकविग्रहः। अलौकिकविग्रहः कथं? होतृसु पोतृसु नेष्टृसु उद्गातृसु इति अलौकिकविग्रहः।
चार्थे द्वन्द्वः इत्यनेन समासः प्रातिपदिकसंज्ञा सुब्लुक् किम् आयातम् होत्रिपोत्रि नेष्ट्रि उद्गात्रि इति आयातम् होत्रिपोत्रि नेष्ट्रि उद्गात्रि इत्यवस्थायाम् आनङ्कृतो द्वन्द्वे इत्यनेन सूत्रेण किमुच्यते उत्तरपदे परतः ऋदन्तस्य आनङ् इति आदेशः भवति अतः कथयति नेष्टृशब्दस्य एव उत्तरपदपरकत्वात् उत्तरपदं समासे चर्मावयवे रूढत्वं यस्य भवति नाम चर्मावयवरूपः यः चर्मावयवरूपं यद् भवति तद् उत्तरपदं भवति नाम अन्तिमं पदम् एव उत्तरपदं तत्र व्यवह्रियते अथवा अतः उत्तरपदपरकत्वात् नेष्टृशब्दः यः वर्तते उपान्तिमः यः नेष्टृशब्दः वर्तते तस्य एव आनङ् इति आदेशः भवति का स्थितिः जायते आनङः आनु इति अवशिष्यते का स्थितिः जायते चेत् होत्रिपोत्रि नेष्ट आन् उद्गात्रि खलु नेष्ट्र इत्यस्य रिवर्णः यः अस्ति तस्य स्थाने आन् इति भवति अतः होत्रिपोत्रि नेष्टान् उद्गाता ततः नकारस्य लोपः भवति आन् इत्यस्य नकारस्य लोपः भवति होत्रिपोत्रि नेष्टा उद्गाता इति लभ्यते उद्गात्रि इति लभ्यते ततः परं होत्रिपोत्रि ने गुणः भवति होत्रिपोत्रि नेष्टा उद्गात्रि होत्रिपोत्रि नेष्टोद्गात्रि इति ततः प्रथमाविभक्तेः बहुवचने होत्रिपोत्रि नेष्टोद्गातारः इति भवति एवं खलु जस् प्रत्ययः भवति होत्रिपोत्रि नेष्टोद्गात्रि जस् जसः अस् अवशिष्यते तत्र ऋ यः वर्तते वर्णः तस्य स्थाने गुणः भवति ऋतोङि सर्वनामस्थानयोः ततः तत्र अर् इति आयाति ऋतोङि सर्वनामस्थाने किं कथयति ऋकारान्तस्य अङ्गस्य ङौ परतः सर्वनामस्थाने च परतः गुणो भवति एवं खलु अतः का स्थितिः जायते गुणः नाम स च रपरसन् भवति ऋवर्णस्य स्थाने अर् इति भवति तर्हि होत्रिपोत्रि नेष्टोद्गातर् जस् इत्यवस्थायां रदन्तत्वम् अस्य वर्तते इति कृत्वा उपधादीर्घः भवति एवं खलु अप्तृन्द्र च नप्तृनेष्ट्रि अप्तृन्द्र च नप्तृनेष्ट्रि स्वस्ति होत्रिपोत्रि प्रशास्त्रूणाम् इत्यनेन अतः तत्र उपधादीर्घे सति होत्रिपोत्रि नेष्टोद्गातार् जस् गातार् अस् मेलनेन गातारस् उद्गातारस् सस्य ऋतुविसर्गे सति होत्रिपोत्रि नेष्टोद्गातारः इति प्रयोगः सिद्धः भवति इत्यर्थः समीचीनम् अस्तु अग्रे कथयति अग्रे किं कथयति नाम अयं यः आनङ् इति आदेशः वर्तते आनङ्कृतो द्वन्द्वे इत्यनेन सूत्रेण क्रियमाणः यः आदेशः वर्तते सः आदेशः प्रकृते उपान्तिमस्य नेष्ट्र इति शब्दस्य एव भवति उत्तरपदपरकत्वात् अग्रे कथयति अग्रे पश्यन्तु न तु होत्रिपोत्रि शब्दयोः अपि प्रथमः शब्दः ऋकारान्तः वर्तते होतृ
द्वितीयः शब्दः वर्तते पोत्री, तस्य ऋवर्णस्य स्थाने अयम् आनङ् इति आदेशः न भवति। कुतः न भवति? तत्र कारणं कथयति। उत्तरपदस्य मध्यमपदव्यवहितत्वेन, उत्तरपदं किं वर्तते समग्रेऽपि समासे इति चेत् अन्तिमं यत् पदं तदेव उत्तरपदम्, उद्गात्री इति। तस्य मध्यमपदव्यवहितत्वेन, मध्यमपदं यद् वर्तते तेन व्यवधानं वर्तते खलु। तच्च किं नेष्ट्रि इति। अतः व्यवधानत्वेन होत्रिपोत्रिशब्दयोः उत्तरपदपरकत्वाभावात्, अतः होत्रि इति शब्दाय, होत्रि इति शब्दस्य कृते, पोत्रि इति शब्दस्य कृते तत्र परे उत्तरपदं न लभ्यते। आनङ्कृतो द्वन्द्वे उत्तरपदे इत्यस्मिन् अधिकारे तत्सूत्रं पठितम् इति कृत्वा उत्तरपदे परकत्वे सत्येव तत्र भवितुम् अर्हति आनङ् इति आदेशः, अन्यथा न भवति। उत्तरपदत्वञ्च अन्तिमस्य एव भवति। अतः प्रकृते होत्रि इति शब्दः यः, पोत्रि इति शब्दः च यः वर्तते तस्य उत्तरपदलाभः एव नास्ति, उत्तरपदपरकत्वम् एव नास्ति इति कृत्वा, कुतः नेष्ट्रि इति मध्यमपदेन व्यवधानं मध्ये कृतं वर्तते इति। अतः अनयोः ऋवर्णस्य स्थाने आनङ् इति आदेशः न भवति। अतः होत्रिपोत्रि नेष्टोद्गातारः इति नेष्टशब्दस्य एव आनङः परम् अयं प्रयोगः लभ्यते। एवं खलु। अग्रे कथयति, किं कथयति? ननु तर्हि होता पोता नेष्टोद्गातारः इति कथम्? भोः, प्रयोगः तु आनङ्युक्तः अपि श्रूयते, आनङ्सहितः अपि प्रयोगः श्रूयते। कः इति चेत् होता पोता नेष्टोद्गातारः। अत्र पश्यतु, होता इति कथं श्रूयते? किमर्थं होत्रि इति न श्रूयते? कुतः? यतः आनङ् इति आदेशः ऋवर्णस्य स्थाने जातः वर्तते। एवं पोता इत्यत्रापि किमर्थं पोत्रि इति न श्रूयते? किमर्थं पोता इति श्रूयते चेत् आनङ् आदेशः जातः वर्तते, अतः श्रूयते खलु। एवं नेष्टा इत्यत्र तु भवता पूर्वं प्रतिपादितमेव, परन्तु होता पोता इत्यत्रापि आनङ् दृश्यते खलु। स च प्रयोगः साधुप्रयोगः एव, इष्टः एव अस्ति। तर्हि तत्र कथम् आनङ्? तत् कथयति। इत्यत आह किमाह द्वयोरिति। मूले पश्यन्तु, द्वयोः द्वन्द्वं कृत्वा पुनर्द्वन्द्वे तु होता पोता नेष्टोद्गातारः इति। अर्थात् आदौ अत्र आहत्य चत्वारः सन्ति खलु ऋकारान्ताः, होतृ इति, पोतृ इति, नेष्टृ इति, उद्गात्री इति च। एतेषु चतुर्षु आदौ द्वयोः द्वन्द्वः कर्तव्यः, ततः पुनः द्वन्द्वः कर्तव्यः। तथा क्रियमाणे तत्र सर्वत्रापि आनङ् लभ्यते। तत् कथं? तत् पश्यन्तु, अग्रे कथयति। होता च पोता च इति द्वयोर्द्वन्द्वः। एवं खलु। होता च पोता च, अनयोः द्वन्द्वः यदि क्रियते किम् आयाति? होता पोतारौ इति लभ्यते खलु। होता च पोता च अनयोः एव यदि द्वन्द्वः कृतः तर्हि तदेव लौकिकविग्रह अलौकिकविग्रह प्रातिसंज्ञा सुब्लुक् होतृपोतृ इत्यवस्थायां प्रथमस्य होतृ इति पदस्य कृते उत्तरपदत्वं लभ्यते। तच्च कस्य वर्तते? पोतृ इत्यस्य। अतः प्रथमस्य ऋवर्णस्य स्थाने तत्र आनङ् इति आदेशः भवति। अतः होतान् पोतृ न लोपः, होता पोतृ। प्रथमविभक्तेः द्विवचने होता पोतारौ इति सिद्ध्यति। समीचीनम्। कथयति होतृशब्दस्य आनङ् नाम एवं रीत्या विग्रहे कर्तव्य। होतृशब्दस्य आनङ् भवति।
समीचीनम्। ततः कथयति नाम तथा अपरौ यौ द्वौ ऋकारान्तौ स्तः कौ नेष्टृ इति अपि च उद्गातृ इति। ततः तयोः समासः कर्तव्यः, नेष्टा च उद्गाता च इति द्वयोर्द्वन्द्वः। तत्र एवं रीत्या तयोः द्वन्द्वं कृत्वा नेष्टृशब्दस्य आनङ् भवति, नेष्टोद्गातारौ इति लभ्यते। एवं खलु कथयति। ततः इदानीं सम्पन्नयोः अनयोः द्वन्द्वयोः अपि मिथः समासः कर्तव्यः। कथं तद् कथयति अग्रे। होतापोतारौ च नेष्टोद्गातारौ च इति द्वयगर्भः द्वन्द्वः कर्तव्यः। नाम तादृशः द्वन्द्वः इदानीं कर्तव्यः यस्य गर्भे द्वन्द्वद्वयं भवेत्। प्रथमः द्वन्द्वः कः? होतापोतारौ। द्वितीयः द्वन्द्वः कः? नेष्टोद्गातारौ। अत्र तर्हि अनयोः यदा समासः करिष्यते, नाम अनयोः द्वन्द्वयोः द्वन्द्वसमासः करिष्यते, तदा होतापोतारौ च नेष्टोद्गातारौ च इति लौकिकविग्रहः स्थापनीयः। अलौकिकविग्रहः कथम्? होतापोतृ औ नेष्टोद्गातृ औ इति अलौकिकविग्रहः। चार्थे द्वन्द्वः इत्यनेन समासः प्रातिपदिकसंज्ञा सुप्लुकु। तथा किं लभ्यते? होतापोतृ नेष्टोद्गातृ इति लभ्यते। इत्यवस्थायां कथयति अग्रे। तत्र नेष्टोद्गातृशब्दे उत्तरपदे, तर्हि उत्तरपदमिदानीं किं वर्तते? नेष्टोद्गातृ इति वर्तते, न तु उद्गातृ इति वर्तते। यतः अस्माभिः समासार्थं तत्र द्वन्द्वद्वयं स्वीकृतम्। अतः उत्तरपदं नेष्टोद्गातृ इति भवति। अतः तद् उत्तरपदे परतः पूर्वपदं यद् वर्तते होतापोतृ, तस्य आनङादेशः भवति। आनङि गकारः इत् ङित्वात् अन्तादेशः अकारः उच्चारणार्थः। अन्तर्वर्तिनीं विभक्तिमाश्रित्य पदत्वान् नकारस्य लोपः। समीचीनम्। अतः का स्थितिः? तद् सर्वापि स्थितिः उक्ता एव, वयमपि वदामः। होतापोतृ नेष्टोद्गातृ इति खलु स्थितिः। आनङि सति होतापोतान्, होतापोतृ इत्यस्य ऋकारस्य आनङ् कृतः, होतापोतान् नेष्टोद्गातृ। ततः परं तदेव न लोपः, होतापोता नेष्टोद्गातृ इति शब्दः लभ्यते। ततः प्रथमविभक्तेः बहुवचने होतापोता नेष्टोद्गातारः इति प्रयोगः अपि लभ्यते। कथयति नेष्टोद्गातृशब्दे आदगुणश्च, सः तु अस्माभिः यथा पूर्वं कृतः तद्वत् अत्रापि नेष्टोद्गाता एवं खलु। नेष्टा उद्गाता अनयोः गुणः भवति नेष्टोद्। अतः अयमपि प्रयोगः लभ्यते। कः? होतापोता नेष्टोद्गातारः इति। समीचीनम्। अतः एव एतादृशप्रयोगद्वयं तत्र लभ्यताम्। प्रयोगद्वयस्य प्राप्तिः यथा स्यात् तदर्थं काचित् युक्तिः अत्र दृष्टा। अतः एव मूले तत्र उक्तं खलु, द्वयोर्द्वयोर्द्वन्द्वं कृत्वा पुनर्द्वन्द्वे तु होतापोता नेष्टोद्गातारः इत्यपि प्रयोगः सिद्ध्यति। एवं तर्हि एतेन उदाहरणेन इतोपि द्वन्द्वसमासः कथं कर्तुं शक्यते? एकस्य एकेन पदेन सह अथवा बहूनां मिथः अपि समासः भवति। यत्र चिन्तयन्तु चतुर्षु द्वन्द्वः कर्तव्यः वर्तते, तर्हि तत्र आदौ आद्ययोः द्वयोः द्वन्द्वं कृत्वा पश्चात् अनन्तरं विद्यमानयोः द्वयोः द्वन्द्वं कृत्वा ततः तत्र पुनः द्वन्द्वं विधाय तथा रीत्या अपि द्वन्द्वसमासः भवितुम् अर्हति। अपि च पृथक् पृथक् विद्यमानानां पदानां तु द्वन्द्वसमासः भवत्येव, तत्र तु क्लेशः नास्ति। अतः
एतद् ऋकारान्त पदव्याजेन अत्र एवम् उक्तम्, अन्येषु पदेषु अपि एवं कर्तुं शक्नुमः। रामकृष्ण श्याम घनश्यामाः इति तत्र रामश्च कृष्णश्च श्यामश्च घनश्यामश्च एवं पृथक् पृथक् अपि कर्तुं शक्यते। आदौ तत्र त्रयाणामपि द्वयोः द्वयोः अपि समासं कृत्वा पुनः द्वन्द्वः अपि कर्तुं शक्यते। प्रक्रियायां यथा यथं तत्र ये ये भेदाः व्यत्यासाः भवन्ति ते तु अस्माभिः मनसि स्थापनीयाः एव। कुतः? यथा अत्र पश्यन्तु, यदा तु पृथक् पृथक् होतृपोतृनेष्टोद्गातारः इत्यत्र पृथक् पृथक् यदा समासः कृतः द्वन्द्वः, तदा उपान्त्यस्यैव नेष्टृशब्दस्य आनङ् आदेशः जातः। अतः होतृपोतृनेष्टोद्गातारः इति प्रयोगः लब्धः। यदा द्वयोः द्वयोः पृथक् पृथक् समासः कृतः, ततः परं तयोः पुनः समासः कृतः, तदा तत्र होतापोतानेष्टोद्गातारः इति अपि सर्वत्र आनङः प्रवृत्तियुक्तः प्रयोगः अपि लब्धः। समीचीनम् इति कश्चन विचारः अस्माभिः पठितः। एतावता च चार्थे द्वन्द्वः इति सूत्रे अन्तर्भूतः विषयः अपि पठितः भवति। एवं तर्हि एतावता अस्माभिः कः चार्थः, कस्मिन् कस्मिंश्च चार्थे समासः भवितुमर्हति, अतः अपि च द्वन्द्वगर्भः द्वन्द्वः अपि सम्भवति, द्वन्द्वद्वयगर्भः अपि द्वन्द्वः सम्भवति इति अपि एकं निदर्शनम् अस्माभिः दृष्टम्। समीचीनम्। इदानीम् अग्रे समास यथा ह्यः अपि उक्तमासीत्, समासविधायकं द्वन्द्वसमासविधायकं सूत्रं तु एकमेव वर्तते। चार्थे द्वन्द्वः तावदेव। तत्रापि द्वयोः एव चार्थयोः समासः सम्भवति। अनयोस्तु समुच्चये अन्वाचये च चार्थे समासः न भवति, असामर्थ्यात् सामर्थ्याभावात् इति। एवञ्च तत्र अधुना अग्रे कः विचारः अस्ति इति चेत्, पश्यन्तु, अस्माभिः इतः पूर्वं पठितेषु त्रिषु अपि समासेषु विस्तरेण सर्वेपि विषयाः सूक्ष्मतया पठिताः। तत्र समासे केन पदेन पूर्वं भाव्यं, केन पदेन परतया भाव्यम् इति कश्चन मुख्यः विषयः भवति, सूक्ष्मः च विषयः भवति, यत्नेन सः विषयः अस्माभिः इतः पूर्वं त्रिषु अपि समासेषु ज्ञातः। अव्ययीभावे अपि, तत्पुरुषे अपि, बहुव्रीहौ अपि। अतः द्वन्द्वे अपि, द्वन्द्वसमासे अपि कस्य पूर्वनिपातः स्यात्, तस्मिन् विषये अस्ति कश्चन विचारः किम्? बहवः विचाराः सन्ति। द्वन्द्वसमासे पूर्वनिपातसन्दर्भे अस्माभिः बहुविधाः विचाराः बुद्धौ स्थापनीयाः भवन्ति। तान् विचारान् स्वीकृत्य एव वयं तत्र द्वन्द्वे निर्णयं कर्तुं शक्नुमः, यत् केन पदेन पूर्वं भाव्यं, केन पदेन परतः भाव्यम् इति। तदर्थं तत्र द्वन्द्वे अस्माभिः कानिचन सूत्राणि पठिष्यन्ते अग्रे। यथा चार्थे द्वन्द्वः इत्यस्मात् सूत्रात् परं सूत्रं वर्तते उपसर्जनं पूर्वम् इति। तस्य तु अस्माभिः पूर्वं पठनं कृतमेव। ततः राजदन्तादिषु परं द्वन्द्वे घी अजाद्यदन्तम् अल्पाच्तरम्, ततः कानिचन वार्तिकानि अपि सन्ति। अतः एतावन्ति सूत्राणि इमानि अस्माभिः त्रिचतुराणि द्वन्द्वे तत्र पूर्वनिपातः भवतु वा परनिपातः भवतु वा इति एतां व्यवस्थां ज्ञातुम् अग्रे पठिष्यन्ते। तत्र प्रथमतया सूत्रं पठ्यमानं वर्तते
राजदन्तादिषु परम् इति तस्य सूत्रस्य विग्रहः कथमिति चेत् आदौ पदच्छेदं पश्यन्तु। राजदन्तादिषु इति एकं प्रथमं पदं सप्तमी विभक्तेः बहुवचनान्तं, परम् इति प्रथमा विभक्तेः बहुवचनान्तं भवति। तत्र राजदन्तादिषु इत्यत्र विग्रहः द्रष्टव्यः। राजदन्तः आदिः येषां ते राजदन्तादयः इति भवति। अस्मिन् पदे बहुव्रीहि समासः वर्तते, स च अस्माभिः पूर्वं पठितः एव। अत्र इतः पूर्वं पठितं यत् सूत्रम् उपसर्जनं पूर्वम् अष्टाध्याय्यान्, तस्मात् उपसर्जनम् इत्यनुवर्तते। पूर्वम् इति तु नानुवर्तते। कुतः? यतः अत्र परम् इति पदस्य निवेशः कृतः वर्तते। परम् इति पदनिवेशात् पूर्वम् इत्यस्य अनुवर्तनं न भवति, परन्तु उपसर्जनम् इत्यस्य तु भवति। अस्तु, तत्र सूत्रार्थः द्रष्टव्यः वर्तते। एतत् सूत्रगतः विचारः कर्तव्यः वर्तते। कथम् अस्य सूत्रस्य द्वन्द्वेन सम्बन्धः भवति तदपि द्रष्टव्यं वर्तते। परन्तु ततः अपि पूर्वं वयं राजदन्तादिगणे के शब्दाः पठिताः सन्ति इति अवधानेन सर्वमपि शब्दम् एकवारं शृणुमः। राजदन्तादिगणः मम पुरतः वर्तते। अहं तत्र विद्यमानान् शब्दान् इदानीं पठितुम् आरभे। भवन्तः शृण्वन्तु एकवारम्। एकैकस्मिन् शब्दे अवधानं कुर्वन्तु। अग्रे करिष्यमाणेषु विचारेषु प्रयोजनाय भवति। कथं तत्र शब्दाः इति चेत् राजदन्तः, अग्रेवणं, लिप्तवासितं, नग्नमुषितं, सिक्तसंभृष्टं, मृष्टलुञ्चितं, अवक्लिन्नपक्वम्। ततः परं वर्तते अर्पितोक्तम्, उक्तगाढम्, उलूखलमुसलम्, तण्डुलकीण्वम्, दृशदुपलम्, आरड्वायनि, आरग्वायनबन्धकी, चित्ररथबाह्लीकम्, अवन्त्यश्मकम्, शूद्रार्यम्, स्नातकराजानौ, विश्वक्सेनार्जुनौ, अवक्षिभ्रुवम्, दारगवम्, शब्दार्थौ, धर्मार्थौ, कामार्थौ, अर्थशब्दौ, अर्थधर्मौ, अर्थकामौ, वैकारिमतम्, गाजवाजम्, गोजवाजम्, गोपालिधानपूलासम्, अग्रे गोपालधानीपुलासम्, पूलासकारण्डम्, पूलासककुरण्डम्, स्थूलासम्, स्थूलपूलासम्, उशीरबीजम्, जिज्ञास्थि, सिञ्जास्थम्, सिञ्जाश्वत्थम्। ततः अग्रे चित्रास्वाती, चित्रस्वाती, भार्यापती, जम्पती, क्षन्तव्यः, भार्यापती एतस्मादनन्तरं वर्तते दम्पती, ततः जम्पती, ततः जायापती, पुत्रपती, पुत्रपशु, केशश्मश्रू,
शिरोबीजु, शिरोबीजम्, शिरोजानु, सर्पिमधुनी, मधुसर्पिषी, आद्यन्तौ, अन्तादि, गुणवृद्धि, वृद्धिगुणौ इति राजदन्तादयः। एते शब्दाः राजदन्तादिगणे सन्ति तत्र पठिताः। भवतु। इदानीं सूत्रार्थे दृष्टिं कुर्मः। किं कथयति चेत् व्याख्यात्रा कथं प्रवेशः क्रियमाणः अस्ति तत् पश्यामः। उपसर्जनं पूर्वम् इत्यनुवर्तते, तदाह एष्विति। पश्यन्तु सूत्रार्थम्। एषु नाम राजदन्तादिषु, राजदन्तादिगणे पठिताः सन्ति ये शब्दाः, तेषु। अतः एव कथयति अग्रे राजदन्तादिषु इत्यर्थः। ततः किं कथयति? पूर्वप्रयोगार्हं परं स्यात् खलु। नाम पूर्वप्रयोगः यस्य, पूर्वप्रयोगे यस्य केनचन विधानेन अर्हता वर्तते सः पूर्वं न तिष्ठेत्, परन्तु तस्य परतया स्थितिः स्यात्, सः परः स्यात्। अतः पूर्वप्रयोगार्हं यद् वर्तते तत् परं स्यात् इति व्याख्याता कथयति। किं कथयति? पूर्वप्रयोगार्हम् इत्यतः प्राक् उपसर्जनम् इति बोध्यम्। पूर्वप्रयोगार्हम् इत्युक्तं खलु सूत्रे। ततः पूर्वम् उपसर्जनं योजयन्तु इति, यतः तस्यापि अनुवर्तनम् आयाति खलु। अतः सूत्रार्थः कथं कर्तव्यः? एषु उपसर्जनं पूर्वप्रयोगार्हम्। नाम राजदन्तादिषु, राजदन्तादिगणे पठितानि यानि पठिताः ये शब्दाः सन्ति, तेषु यत् उपसर्जनं वर्तते, उपसर्जनं सर्वदा पूर्वप्रयोगार्हमेव भवति खलु। उपसर्जनं पूर्वम् इत्यनेन यद् उपसर्जनं वर्तते पूर्वप्रयोगार्हं, तस्य तत्परं स्यात्, तस्य परतः प्रयोगः स्यात् इति। प्रकृते पूर्वम् इत्यपि अनुवर्तते, सत्यम्। अतः एव एतादृशः अर्थः लभ्यते खलु। पूर्वप्रयोगार्हं यद् वर्तते तत् परं स्यात् इति। मया पूर्वम् उक्तम् आसीत् पूर्वम् इति नानुवर्तते, परन्तु तथा नास्ति, पूर्वम् इत्यस्यापि अनुवर्तनम् अस्ति एव। अतः एव तस्यापि तत्र सूत्रे निवेशः भवति। तस्य अपवादत्वेन अत्र उच्यते। नाम पूर्वप्रयोगार्हं यद् वर्तते तस्य परतः प्रयोगः भवति, तस्य परनिपातः भवति इत्यर्थः। अस्तु, भवतु। प्रयोगे प्रविशामः। उदाहरणमस्ति राजदन्तः इति। कथयति दन्तशब्दस्य षष्ठी तत्पुरुषे अप्रधानतया उपसर्जनत्वेपि परनिपातः। पश्यन्तु, राजदन्तः इति कथं विग्रहः कर्तव्यः? दन्तानां राजा इति खलु विग्रहः कर्तव्यः। तर्हि तत्र समासः केन वक्तव्यः इति चेत् षष्ठी इत्यनेन समासः खलु वक्तव्यः। एवं किल? षष्ठी इत्यनेन यदि समासः तत्र वक्तव्यः तर्हि षष्ठी इति पदं तु प्रथमान्तं, प्रथमानिर्दिष्टं समासे उपसर्जनं। तर्हि प्रथमानिर्दिष्टं समासे उपसर्जनम् इति यदि उच्येत तर्हि प्रकृते षष्ठ्यन्तं यत् पदं वर्तते दन्त, दन्त इति कथं लभ्यते इति चेत् तद् अलौकिकविग्रहः समासः प्रातिपदिकसंज्ञा सुबुलुक्, ततः परं दन्तराजन् इत्येव खलु लभ्यते। अतः राज्ञः पुरुषः इतिवत् दन्तानां राजा इत्यत्रापि तत्र षष्ठ्यन्तस्य
दन्त इति शब्दस्य पूर्वनिपातः स्यात् उपसर्जनत्वात्। प्रथमानिर्दिष्टं समासोपसर्जनम् इति शास्त्रबलात्। तथा चेत् दन्तराजः इति अनिष्टः प्रयोगः स्यात्। अपेक्षितस्तु प्रयोगः राजदन्तः इत्येव। एवं तर्हि प्रकृते पूर्वप्रयोगार्हं किं वर्तते इति चेत् दन्त इति पदम्। एवं खलु? तस्य परनिपातः एतेन सूत्रेण भवति। अतः प्रथमान्तं सन्नपि दन्त इति पदम्, अथवा प्रथमान्तः सन्नपि दन्त इति शब्दः अत्र परतः निपात्य, परतः तस्य निपातः, परतः प्रयोगः भवति इत्यर्थः। अपि च पश्यन्तु किं कथयति व्याख्याता, किं कथयति। प्रथमानिर्दिष्टं समासे उपसर्जनम् इति दृष्ट्या अपि तस्य उपसर्जनम् अस्ति एव, परन्तु कथयति षष्ठी तत्पुरुषे अप्रधानतया उपसर्जनत्वे अपि दन्तानां राजा खलु, अतः तस्य गौणत्वेन अपि उपसर्जनत्वं वर्तते। राजदन्तः इत्यनेन तत्र दन्तानां यः राजा वर्तते, नाम मुख्यः प्रधानः यः दन्तः वर्तते, सः तत्र बोध्यते। न तु सर्वेपि दन्ताः तत्र बोध्यन्ते, अवबुध्यन्ते। अतः दन्तपदस्य प्रकृते अप्रधानता वर्तते। एवं खलु? अतः अप्रधानत्वात् उपसर्जनत्वे अपि अस्य, नाम उभयविध उपसर्जने सत्यपि प्रथमानिर्दिष्टं समासे उपसर्जनम् इत्यनेनापि अप्रधानतया उपसर्जनत्वे सत्यपि उपसर्जनं नाम गौणम्, उपसर्जने सत्यपि अस्य परनिपातः एव भवति। अतः राजदन्तः इति प्रयोगः भवति। राजन् इत्यत्र विद्यमानस्य नकारस्य लोपः भवति, राजदन्तः इति प्रयोगः सिद्ध्यति इति। कश्चन राजदन्तादिगणे पठितं प्रथमम् एव उदाहरणमत्र प्रदत्तम्। समीचीनम्। तर्हि भोः, अयं विषयः तु षष्ठीसमासप्रकरणे खलु वक्तव्यः। अत्रागत्य षष्ठी तत्पुरुषस्य व्यवस्थां द्वन्द्वे कथयति चेत् कथं भोः? षष्ठी समासप्रकरणं विस्तरेण पठितं, तत्रैव अयं परनिपातः चर्चनीयः आसीत्। अत्र आगत्य कुतः उच्यते इति चेत् तद्विषये कथयति अग्रे, व्याख्याता स्पष्टीकरोति। इह गणे राजदन्त अग्रेवणम्, अग्रेवणम् इति शब्दः पठितः आसीत् अस्माभिः गणपाठसमये, भवन्तः स्मरेयुः। राजदन्त अग्रेवणादिशब्दास्तत्पुरुषाः, नाम इमे शब्दास्तु तत्पुरुषाः सन्ति। परन्तु विश्वक्सेनार्जुनादयः द्वन्द्वाश्च पठिताः। अत्र तत्पुरुषाः एव शब्दाः पठिताः इति नास्ति। गणपाठम् अवधानेन पश्येत् चेत् तत्र तत्पुरुषाः, तत्र द्वन्द्वाः अपि शब्दाः पठिताः वर्तन्ते। अतः तेषु द्वन्द्वेषु अथवा तद्द्वन्द्वघटितपदेषु पूर्वप्रयोगार्हं यद् वर्तते तस्य परनिपातः अत्र गणपाठे सामर्थ्यात् भवति इति। यथा विश्वक्सेनार्जुनौ इति कश्चन प्रयोगः वर्तते। विश्वक्सेनश्च अर्जुनश्च तत्र अग्रे वक्ष्यते। अजाद्यदन्तम् इति, नाम अजादिः अदन्तश्च यः शब्दः वर्तते सः द्वन्द्वे पूर्वं प्रयोक्तव्यः। अतः पश्यन्तु, विश्वक्सेनार्जुनौ इति पदे अजाद्यन्तः शब्दः कः इत्येतत् अर्जुनः, अर्जुन इति शब्दः वर्तते। तत्र तस्य आदौ अच वर्तते,
अन्ते च अकारः वर्तते, अतः तस्य पूर्वनिपातः भवितव्यः वस्तुतः। तत्र पूर्वनिपातेन भाव्यं वस्तुतः, नाम अर्जुन इति शब्देन एव तत्र पूर्वतः भाव्यं। विश्वकसेन इति अजाद्यदन्तत्वं न अजादित्वं न भजते इति कृत्वा तस्य पूर्वनिपातः कर्तुं न शक्यते। तथापि प्रयोगस्तु कः अपेक्षितः? विश्वक्सेनार्जुनौ इत्येव अपेक्षितः। नाम अजाद्यदन्तस्य एव तत्र परनिपातः अपेक्षितः वर्तते। अतः तादृशप्रयोगेषु अजाद्यन्तस्य परनिपातार्थम् अत्र गणे तस्य शब्दस्य निवेशः कृतः। एवमेव अन्येपि शब्दाः तत्र वर्तन्ते। गणपाठः अवधानेन अवलोक्यते यदि प्रयोजनं ज्ञायते यत् द्वन्द्वाः अपि तत्र शब्दाः केचन पठिताः सन्ति। अतः द्वन्द्वप्रकरणे तदुपन्यासः। अतः द्वन्द्वप्रकरणे अत्र आगत्य तदुपन्यासः, तस्य उपन्यासः, तस्य नाम कस्य? राजदन्तादिषु परम् इति सूत्रस्य उपन्यासः अतः अत्र आगत्य कृतः इति कथयति। विश्वक्सेनार्जुनौ इत्यत्र अजाद्यदन्तम् इति अर्जुनशब्दस्य पूर्वनिपाते प्राप्ते राजदन्तादिषु परम् इत्यनेन परनिपातः इत्यर्थः। एवञ्च एतदर्थं प्रकृते आगत्य इदं सूत्रं पठितम् अस्ति इति अस्ति भोः। भवतु राजदन्तादिषु परम् इति सूत्रे अन्योऽपि विचारः तत्र अग्रे करिष्यते। तं विचारं वयम् अग्रे पठिष्यामः। सद्यः अद्यतनपाठः अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य तदुक्तैः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। शुभदिनम्।